श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं सर्गं 9। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णम् आयतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसंकुलं मार्गमानस्तु वैदेही सीतामायतलोचनां सर्वतः परिचक्राम हनुमान् अरिसूदनः उत्तमं राक्षसावासं हनुमान् अवलोकयन् आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विशानैर्द्विरथैस्त्रिविशानैस्तथैव च परिक्षिप्तमसम्बाधं रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतं तन्नक्रमकराकीर्णं तिमिङ्गलजशाकुलं वायुवेगसमाद्धूतं पन्नकैरिव सागरं याहि वैश्रवणे लक्ष्मीर्याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च दादृशी तद्विशिष्टा वा रुद्धिरक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थं वेश्मचान्यत् सुनिर्मितं बहुनिर्यूहसंकीर्णं ददर्श पवनात्मजः ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यत् विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तत् राक्षसेश्वरः ईहामृहसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसंकाशैः उल्लिखद्भिरिवाम्बरं कूडागारैः शुभाकारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकं जालवातायनैर्युक्तं काञ्चनैस्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रभववेदिकं विद्रुमेण विचित्रेण मणिभिश्च महागणैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितं चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम् कूटागारैर्वराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः तत्रस्तस्य तदा गन्धं पानभक्ष्यान्नसम्भवं दिव्यं सम्मूर्छितं जिक्रत् रूपवन्तमिवानिलं सकन्दस्थं महासत्वं बन्धुर्बन्धुमिवोत्तमम् इत एहीत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितशालां
ददर्श महतीं शुभां रावणस्य मनाकान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविभूषितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्ताभिश्च प्रवालैश्च रूप्य चामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां समैरुजुभिरत्युच्चैः समन्तात् सुविभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्याकुदयास्तीर्णां पृथिवीलक्षणाङ्कया पृथिवीमिव विस्तीर्णां सराष्ट्रगृहमालिनीं नादितां मत्तविहकैर्दिव्यगन्धादिवासितां पराद्यास्तरणो भेदां रक्षोदिबनिवेशितां धूम्रामगरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनःसंह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियःसंजननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्येयं पुरी भवेत् सिद्धिर्वेयं पराहि स्यात् इत्यमन्यत मारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेद्यभ्यमान्यत ततो पश्यत्कुतासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेशविभूषितं परिवृत्तेर्धरात्रे तु पाणनिद्रावशं गतं क्रीडित्वोपरतं रात्रौ सुष्वापबलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्धरभूषणं निःशब्दहंसप्रमरं यथा बद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षीणि मारुतिः अपश्यद्बद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानीव बद्मानि तासां भूत्वा क्षपाक्षये पुनर्संवृत्तभद्राणि रात्राविव बभुस्तथा इमानि मुखबद्मानि नियतं मत्तषट्पथाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यत श्रीमान् उपपत्या महाकपिः मेनेहि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिर्स्त्रीभिर्विराजिता शारदीव प्रसन्नाद्यौ ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमान् ताराभिरभिसंवृतः याश्च वन्देऽम्बरात् ताराः
पुण्यशेषसमावृताः इमास्ताः सङ्गदा कृत्स्ना इति मेने हरिस्तदा तारानामिव सुव्यक्तं महतीनां सुबार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्रक् प्रकीर्णवरभूषणाः पानव्यायाम् अकालेषु निद्रापहृतचेतसः व्यावृत्ततिलकाः काश्चिदुत्प्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परमयोषितः मुक्ताहारवृताश्चान्याः काश्चित् विस्रस्तवाससः व्याविद्धरशनादामाः किशोर्य इव वाहिताः सुकुण्डलधराश्चान्या विच्छिन्नमृतितस्रजः गजेन्द्रमृतिदाः फुल्ला लता इव महावने चन्द्रांशुकिरणाभाश्च हाराः कासाञ्चिदुक्कडाः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः गादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाहा इवाभवन् हंसकारण्डवाकीर्णाः चक्रवागोपशोभिताः पापका इव तारेजुर्जगनैः पुलिनैरिव इङ्गिनीजालसंकोशास्ता हेमविपुलाम्बुजाः भावक्राः यशस्तीराः सुप्ता नद्य इवा बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पदाका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ववल्कुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषां मुखमारुतसंसर्गान् मन्दं मन्दं सुयोषिताम् शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदननिःश्वासः सिषेवे रावणं तदा रावणाननशङ्गाश्च काश्चित् रावणयोषितः मुखानि स्म सपत्नीनाम् उपाजिक्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहून् उपनिदायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्याणि प्रमतास्तत्र शिशिरे अन्या वक्षसि चान्यस्याः तस्याः काश्चित् पुनर्भुजम् अपरा त्वङ्गमन्यस्यास्तस्याश्चाप्यपरा भुजौ ऊरुपार्श्वकडीभृष्टम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुकाः अन्योन्यभुजसूत्रेण स्त्रीमालाकृतिता हि सा
मालेव क्रदिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे बासी फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयं व्यतिवेष्टितसुस्कन्दम् अन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न दासां योषितां तथा विवेकशक्य आदातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्दा निमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च याः कन्यास्तस्य कामवशं गताः युद्धकामेन ताः सर्वा रावणेन हृता स्त्रियः समदामदनेनैव मोहिता काश्चिदागदाः। श्लोकास् 71-74 मोक्षाब्धिरागम्। न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजां तु न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्दस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा यथा राक्षस राजभार्याः सुजातमस्येति हि साधुबुद्धेः। पुनश्च सोचिन्त यदार्थरूपो ध्रुवं विशिष्टा गुणदो हि सीता अदायमस्यां कृतवान् महात्मा लङ्केश्वरकष्टमनार्यकर्म इति श्रीमद् रामायणे सुन्दरकाण्डे 9मः सर्गः।